श्रीवाराही माता देवताभ्यो नमः शुद्धोदकस्नानं करिष्ये। ॐ गं गणानान्त्वा गणपतिगुं हवामहे कविं कवीना उपवस्त्रवस्त्रवं ज्येष्ठराजं ब्रह्मणः ब्रह्मणस्पत आडस्पृण्णन्दुकुतिभिस्सीदसाधनं महागणाधिपतये नमः। श्रीवाराही माता देवताभ्यो नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मतिं लक्ष्मीं जातपितु महावः तां महावगा जातपितु लक्ष्मीर्मुनपगामिनीं यस्यां हिरण्यं विन्ध्येयं गावश्वं पुरुषानहम् अश्वपूर्वां व्रतमध्यां हस्तिनाथप्रबोधिनीं ऋगं देवी उपपदिगश्रीर्मार्थे विगुचतां कांसोऽस्मितां हिरण्यप्राकारमहर्त्वां ज्वलन्तिकीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां